हरि ओम। ओम चिंत्या व्यक्त रूपाय निर्गुणाय गुणात्मने समस्त जगदाधार मूर्तये ब्रह्मणे नमः। नमः सूर्याय। इदानीं समेषां छात्राणां ज्योतिषानुरागिणां च सुस्वागतम् अत्र वर्तते। ई स्नातकोत्तर पाठ्यक्रमेऽस्मिन् इदानीम् अद्यतनीय यत् पाठं वर्तते भवतां समक्षं यस्य चर्चा मया क्रियते षोडशपत्रस्य एकादशः पाठः। षोडशपत्रेऽस्मिन् तावत् ज्योतिषशास्त्रस्य यः इतिहासः वर्तते शास्त्रीय निबन्धश्च समाहितो वर्तते। शास्त्रीय निबन्ध नाम्ना तावत् किं गृह्यते अर्थात् ज्योतिष सम्बन्धाः ये केऽपि प्रमुख विषयाः सन्ति तेषां तत् समायोजनम् अस्मिन् पत्रे कृतमस्ति। इतिहासस्य चर्चा विषये चर्चावशादेव भवति। अतः अद्यतनीय यः पाठः वर्तते एकादशः स वर्तते मकरन्दः नरसिंहदैवज्ञस्य अर्थात् मकरन्द आचार्यः कः आसीत्, तेन तावत् कस्य ग्रन्थस्य रचना कृता, आचार्य नरसिंहदैवज्ञः तावत् कः अस्ति, तेषां परिचयः कः, कृतिश्च कीदृग् भवति, कीदृशी तावत् तेषां रचना अस्माकं ज्योतिषशास्त्रे गृहीता वर्तते, प्रतिपादिता च वर्तते। एतादृशाः बहवः विषयाः सन्ति येषां स्फुटीकरणं येषां तावत् खण्डनं मण्डनं च अत्र अस्माभिः कर्तुं शक्यते। मया एतस्य चर्चा अस्मिन् पाठे क्रियते। मित्राणि, इदानीम् अस्य पाठस्य यदि उद्देश्यम् अधिकृत्य विचार्यते चेत् पश्यन्तु, अस्य पाठस्य उद्देश्यानि कीदृशानि सन्ति। तत्र प्रथमं भवति तावत् आचार्य मकरन्द दैवज्ञस्य परिचयः ज्ञाने दक्षः भविष्यति। एवमेव मकरन्दस्य ग्रन्थपरिचये तावत् परिज्ञाने निपुणः भविष्यति। एवमेव नरसिंहदैवज्ञस्य परिचय तावत् परिचय परिज्ञाने पटुः भविष्यति। एवमेव आचार्य नरसिंहस्य वंशपरम्परा परिज्ञानेपि दक्षः भविष्यति। एतादृशानि सन्ति अस्माकम् उद्देश्यानि यत् आचार्य मकरन्दम् अधिकृत्य नरसिंहदैवज्ञं च अधिकृत्य तावत् प्रवर्तितो वर्तते। इदानीं भवतां समक्षं यः आचार्य मकरन्दः वर्तते सिद्धान्तस्कन्धस्य तावत् मेढीभूतो, तस्य यदि परिचयः अस्माभिः क्रियते चेत् किं भवति, वस्तुतः अयं काशीवास्तव्यः मकरन्ददैवज्ञः आसीत्। काश्यामेव एतेन तावत् जन्म गृहीतम् एवं च कार्यम् अपि कृतम्। ज्योतिर्विद्सु अतीव ख्यातोऽयम् आचार्यः वर्तते। सः सूर्यसिद्धान्तम् अनुसृत्य मकरन्दसंज्ञकं तावत् ग्रन्थं प्रणीतवान्। ग्रन्थेऽस्मिन् तिथ्यादि साधनं पञ्चाङ्ग साधनादिक विषयाश्च अतीव सारल्येन तावत् विस्तृतरूपेण च प्रतिपादिताः सन्ति। अत्र विविधाः सारण्यः वर्णिताः सन्ति। एतः मकरन्दसारणी इति अभिधानेन जगति विख्यातः सन्ति। सः स्वकीयग्रन्थे सूर्यसिद्धान्तगतसिद्धान्तेषु बीजसंस्कारम् अपि कृतवान्। तद्वशादेव तावत् तेषां ग्रन्थस्य महत्त्वम् अत्र प्रतिपादितं वर्तते। पश्यन्तु, तावत् यदि पाठस्यास्य व्रतचित्रं विचार्यते किं किं वर्तते अस्मिन् पाठे चेत् एतेषां वंशवृक्षः अवश्यमेव ज्ञातव्यः। प्राथम्येन आचार्य रामदैवज्ञस्य नाम आयाति। तस्य पुत्रः भवति भट्टाचार्यः, तस्य सुतः आचार्य दिवाकरः। दिवाकरस्य तावत् पञ्चपुत्राः सन्ति। एकः कृष्णः, अपरः विष्णुः, तृतीयः मल्लारिः, चतुर्थश्च केशवः, यः पञ्चमः वर्तते स वर्तते विश्वनाथः। अत्र आचार्य कृष्णस्य पुत्रद्वयं तावत् उपलभ्यते। एकः शिवः, अपरः नरसिंहदैवज्ञश्च। एतादृशी तावत् प्रवृत्तिर्भवति अस्य। यदि आचार्य मकरन्दस्य कालः तस्य ग्रन्थस्य च परिचयः अस्माभिः उपस्थाप्यते चेत् किं भवति, यदि मकरन्दस्य जन्मकालः तावत्
त्रिंशत्यधिक-त्रयोदश शकाब्द्यां तावत् अनुमीयते। ग्रन्थस्य तावत् सरण्यानुसारम् अस्य ग्रन्थस्य यदि रचनाकालः अनुमीयते चेत् किं भवति, चतुर्दशशतशकाब्दम् एव अनुमीयते अस्माभिः। अस्य ग्रन्थस्य प्रणयनं तावत् काश्याम् एव जातम्। एतायत् स्वयमेव आचार्येण एतस्मिन् विषये तावत् उक्तम् अस्ति। पश्यन्तु, आचार्येण उक्तं यत् श्रीसूर्यसिद्धान्तमतेन सम्यग् विश्वोपकाराय गुरूपदेशात् तिथ्यादिपत्रं वितनोति काश्याम् आनन्दकन्दो मकरन्दनामा। स्वयमेव सूर्यसिद्धान्तमतेन तावत् काश्यां कीदृक् तावत् मकरन्दनाम्ना इदं तिथ्यादिपत्रं वितनोति, अयं श्लोकः तावत् प्राप्यते। अस्य ग्रन्थस्य उपरि तावत् टीकाः केन केन तावत् कृताः पश्यन्तु। अस्मिन् प्रसंगे अस्माभिः विचार्यते चेत् अस्य ग्रन्थस्य उपरि आचार्य दिवाकरेण 40-50 शकाब्दे तावत् एकां टीकां कृतवान्। 88-16 शताब्दे गोकुलनाथ संज्ञकः दैवज्ञेन मकरन्दस्य सारणीम् उपपत्तिं च कृतवान्। एवमेव आचार्य दिवाकर दैवज्ञस्य टीका ग्रन्थः विवरणं संज्ञको वर्तते। विश्वनाथोऽपि मकरन्द ग्रन्थम् अधिकृत्य सोदाहरणं तावत् एकं तावत् ग्रन्थं प्रणीतवान्। पंचांग निर्माणे अस्य महती उपयोगिता वर्तते। काशी क्षेत्रस्थ मिथिला क्षेत्रस्य पंचांगानि प्रायः मकरन्दस्य सारण्यानुसारमेव निर्मितानि भवन्ति मित्राणि। मकरन्दसारणिः आङ्ग्ल भाषायाम् एव प्राप्यते। दहाल महाभागः अस्य ग्रन्थस्य उल्लेखम् एवं करोति यत् मकरन्दकरणं मकरन्दसारणी चैथं मकरन्दस्य द्वौ ग्रन्थौ स्तः। मकरन्दस्य ग्रन्थपरिचयः तस्य आलेखेन अस्माभिः प्रस्तोतुं शक्यते। पश्यन्तु, आचार्य मकरन्दस्य ग्रन्थे एकं तावत् प्राप्यते मकरन्दकरणम्, अपरं च मकरन्दसारणी। टीका विषये यदि स्वरूपं निरूप्यते चेत् किं भवति, गोकुलदैवकृतः उपपत्तिग्रन्थः एकः, मकरन्दसारिण्याः टीका, दिवाकरदैवज्ञस्य विवरणटीका, विश्वनाथदैवज्ञस्य च उदाहरणटीका, आङ्ग्लभाषायाम् अपि अनुदितोऽयं ग्रन्थः मकरन्दसारणी इति। आचार्य मकरन्दस्य तावत् यदि विस्तृत स्वरूपं दृश्यते, यथा आचार्य सुधाकर द्विवेदिना गणकतरङ्गिण्या प्रतिपादितं तद्वशाद् अनेन 14 सूर्यसिद्धान्तानुसारं तिथ्यादि साधनार्थम् एव सारणी रूपो निजनाम प्रसिद्ध्यर्थं स्वनाम्नैव ग्रन्थो वाराणस्यां रचितः। मकरन्द पुष्प रस तदुपपत्तिश्च तरुत्पत्ति उपपत्तिः कंदादिना चातो मकरन्द नामकं ग्रन्थं कुर्वता मकरन्देन तत्र ध्रुवकादीनां संज्ञा कंद बल्ली लता गुच्छादयः कल्पितः। सम्प्रति काशी मिथिलादि प्रदेशेषु मकरन्दत एव साधयन्ति सुधियः तिथिपत्रम्। मकरन्दादौ एवं प्रतिपादितं यथा मया पूर्वमपि उक्तं यत् श्री सूर्य सिद्धान्तमतेन सम्यग् विश्वोपकाराय गुरूपदेशात् तिथ्यादि पत्रं वितनोति काश्याम् आनन्दकन्दो मकरन्दनामा। एवं 14 शताब्द्याम् अस्य ग्रन्थस्य तावत् सारणे निर्माणो जाता। भारतवर्षे सम्प्रति मकरन्दम् एवम् अधीत्य आत्मानं कृतकृत्यं मन्यन्ते जनाः। प्रायः फलवेदिनो ज्योतिर्विदः मकरन्दस्य अन्याः कृतयो तत्र न कुत्रचिदपि स्थाने उपलभ्यन्ते। कुत्रापि तन्नामपि न दृष्टम्, अतो अस्यान्याकृतिः काचिन्नेत्यवबुध्यते। ग्रन्थारम्भ समयस्य वयश्चेत् 40 वर्षसमं कल्प्यते। तदास्य जन्मशकः
खरस विश्वमितः एवं अनुमीयते। मकरन्दोपि दिवाकर दैवज्ञ कृतविवरणं तावत् विश्वनाथ कृतमुदाहरणं च प्रायः सर्वत्रैव लिखितं मुद्रितं च उपलभ्यते। तावत् गोकुलनाथ कृतोपपत्ति रूपा टीका अस्य वस्तुतः शुद्धा बहु आयासेन प्राचीन ज्योतिर्विदां गृहेषु प्राप्यते। अत्र ग्रह साधनार्थं याः सारण्यः सन्ति तासामेव अनुवादो आङ्ग्लभाषायां जान् वेण्टली साहिबेन कृतं। तत्र यदि अस्माभिः द्रष्टुं शक्यते चेत् पश्यन्तु, ए हिस्टोरिकल व्यू ऑफ द हिंदू एस्ट्रोनॉमी बाय जॉन बेंटली अपेंडिक्स नंबर 1 एतस्मिन् तावत् स्तरे मुद्रिताः सारण्योत् शुद्धाः सन्ति तासां पुनः संस्करणम् अपि समुचितं बेंटली साहेब महोदयेन कृतमस्ति। अयि भो मित्राणि, इदानीं यः द्वितीयः आचार्यः भवति सः भवति नरसिंहदैवज्ञः। तस्य यदि परिचयः अस्माभिः उपस्थाप्यते चेत् किं भवति, अस्मिन् प्रसंगेपि आचार्य नरसिंहदैवज्ञेन तावत् बहु कार्यं कृतवान्। सिद्धान्त शिरोमणि ग्रन्थस्य टीका प्रसंगेपि तस्य पाण्डित्यं, तस्य तावत् ज्ञानं च अतीव गाभीरं वर्तते। तत्र मध्यम ग्रह सिद्धिरिति ग्रन्थस्य प्रणेता नरसिंहदैवज्ञः 80+ शताब्दे अभवत्। अस्य पितुः नाम राम आसीत्। अयं ग्रहलाघव ग्रन्थस्य रचनाकार गणेशदैवज्ञस्य भ्राता आसीत्। नरसिंहदैवज्ञस्य महादेवस्य ग्रन्थं ग्रहसिद्धिम् आधारीकृत्य मध्यम ग्रहसिद्धिं ग्रन्थं प्रणीतवान्। आचार्य श्री शंकर बालकृष्ण दीक्षित महाभागेन उक्तमस्ति यत् सः 10+ शताब्दे ग्रह कौमुदिकी नामकं ग्रन्थं प्रणीतवान्। अस्य जन्मकालः 6+ शताब्दम् इत्यनुमीयते। आचार्य नरसिंहदैवस्य यदि कृतिः अस्माभिः निरूप्यते चेत् पश्यन्तु, नरसिंहाचार्यस्य ग्रन्थः मध्यम ग्रहसिद्धि संज्ञकोऽस्ति। अस्य ग्रन्थस्य आधारभूतः ग्रन्थः महादेवस्य कृतेः ग्रहसिद्धि वर्तते। इदमपि प्राप्यते पदस्य अपररचना ग्रहकौमुदी वर्तते। एवमपि वक्तुं शक्यते यत् पश्यन्तु, आचार्य नरसिंहदैवज्ञस्य तावत् ग्रन्थद्वयं मध्यम ग्रहसिद्धि ग्रहकौमुदी च। प्रत्येकस्यापि आचार्यस्य एका परम्परा भवति। एका तया तां परम्पराम् अधिकृत्य आचार्येण तावत् किमपि तावत् रच्यते, कार्यं च क्रियते। अत्र नरसिंहदैवज्ञस्य पूर्वजेषु केशव द्वितीयस्य उल्लेखनीयः ख्यातः कार्यः दैवज्ञः च आसीत्। अयं केशवः विवाह वृन्दावन ग्रन्थकारात् केशवार्काद् भिन्नः दैवज्ञोऽस्ति। दैवज्ञ केशवस्य तावत् मूलस्थानं नन्दिग्रामः कथितः। अस्य गुरुः वैद्यनाथ आसीत्, पिता च कमलाकरः। केशव द्वितीयस्य पुत्रः गणेशः तावत् अभवत्। अयमपि प्रसिद्धि ज्योतिर्विदुषु आसीत्। सः विविधान् ज्योतिषग्रन्थान् लिखितवान्, येषु ग्रहलाघवम् अस्य प्रसिद्धः ग्रन्थो वर्तते। गणेशदैवज्ञस्य भ्राता श्रीरामदैवज्ञो अभवत्। रामदैवज्ञस्य पुत्रः नरसिंहदैवज्ञः आसीत्। अयमेव दैवज्ञः मध्यम ग्रहसिद्धि ग्रन्थं रचितवान्। नरसिंहदैवज्ञः कौशिकगोत्रीयो ब्राह्मणः आसीत्। नरसिंहदैवस्य वंशपरम्परापि एवमपि वक्तुं शक्यते। मित्राणि, अस्मिन् ऐतिहासिक गाथायां यदि अस्माभिः दृश्यते चेत् किं भवति, आचार्य नरसिंहदैवस्य स्थानम् अतीव महत्वपूर्णं वर्तते। आचार्येण तावत् पृथक् पृथक् ग्रन्थरचना च कृता, परन्तु बहव्यः तावत् टीकाः अपि कृताः। यदि अत्र अस्माभिः विचार्यते चेत् किं भवति, वस्तुतः कौशिकगोत्रीयः कमलाकरः आसीत्। तत्र केशवाचार्यः द्वितीयः अभवत् तेन। एवमेव गणेशदैवज्ञः अपि जातः।
तस्य भ्रातः आसीत् श्रीरामदैवज्ञ येन मुहूर्तचिन्तामणि ग्रन्थस्य तावत् रचना कृता। आलेखेन यथा मया उपस्थाप्यते तत्र द्रष्टुं शक्यते आचार्य श्रीरामदैवज्ञस्यैव भ्राता गणेशदैवज्ञः आसीत् एवं श्रीरामदैवज्ञस्य यः पुत्रः आसीत् स आसीत् नृसिंहदैवज्ञः। अनेन प्रकारेण निरूप्यते यथा एवं ज्योतिर्विदां कुले जातः नृसिंहाचार्यः प्रकाशमानः नक्षत्ररूपः प्रतिभाति। मित्राणि, वस्तुतः ऐतिहासिक परिलेखे वचनान्तरेण तावत् प्रमाणस्य सिद्धिः भवति। एकेन आचार्येण यथा येन प्रकारेण तावत् उपस्थापितम् इदम् अभिमतं तदा अन्येन आचार्येण अस्मिन् विषये किम् उच्यते तस्मिन् प्रसंगे यदि अस्माभिः निरूप्यते दृश्यते चेत् किं भवति, वस्तुतः आचार्य पंडित सुधाकर द्विवेदी महोदयस्य नाम ज्योतिष जगति तत्र को न जानाति। तावत् अनेन तावत् आचार्येण न केवलम् आङ्ग्लभाषायां तावत् ज्योतिषशास्त्रस्य बहु प्रचारं प्रसारश्च कृतवान्, अपितु आधुनिक विज्ञाने आधुनिक गणिते यत् किमपि अस्माकं ज्योतिर्विदां कृते आसीत् तस्य समग्रस्यापि विषयस्य उपस्थापनं ज्योतिषेऽपि निबद्धमिति। अतः ऐतिहासिक परिलेखे ऐतिहासिक साक्ष्य संग्रह पूर्वक तस्य निर्माणेऽपि आचार्येण बहु सुष्ठुतया तावत् प्रतिपादितमस्ति। कः प्रतिपादयति? आचार्यः पंडित सुधाकर द्विवेदी स्वकीयं गणकतरङ्गिण्यां तावत् तेन उच्यते अयं कृष्ण दैवज्ञ नन्दनो दिवाकर दैवज्ञ जनकः शिवाग्रजः स्वकीयया तातानुजाभ्यां विष्णु दैवज्ञ मल्लारी दैवज्ञाभ्याम् अधीत विद्यो वाराणस्यां 25 वर्ष वयः काले सूर्य सिद्धांत टीकां सौरभास्याख्यां 35 वय काले भास्कर सिद्धांत शिरोमणि टीकां वासना वार्तिकाख्यां बहुविशेष गभीरां नवीन वासना भूषितां च व्यरचत। अनेन प्रकारेण अस्य वसुख पंचेन्दु समेशके जन्म इति सुनिश्चितकृतम्। देव पंचेन्दु सके सौरभास्यस्य गुणभेद पंचचन्द्रमिति सके शिरोमणि वार्तिकस्य च रचना कृता। अनेन यद्यपि स्वकृत ग्रंथ प्रशंसा विशेषतः कृतम् अनेन तथापि बहुत्रान्यथैव प्रतिपादितम्। यथा गोलाध्याय ज्योत्पत्ति वार्तिके जोगान्तर ज्योपपत्तौ न्यनुपात युक्त्या तदुत्पत्ति वर्णनम सर्वयुक्तम महिरतम एव। गोलाध्याय यंत्राधिकारी चक्र यंत्र वर्णनी यंत्र राजस्य वर्णनम विस्तरतः कृतमस्ति आचार्येण। यंत्र राजस्यैव सुलभाख्यम नामांतरम इति रामेण उक्तम तथा रामचरित यंत्र प्रकाशस्थ यंत्र राज रचना इति सर्वं विस्तरेण तावत् वर्णितं चात्र। एवमत्र वार्तिके तथा सौरभाष्ये बहवः विशेषाः वर्तन्ते। सौरभाष्यं सम्पूर्णं वार्तिकं तावत् काशी राजकीय पुस्तकालये शुद्धं प्राचीनं दर्शनाहं वर्तते। एवं आचार्येण सुधाकर द्विवेदिना प्रोक्तं यत् काशी राजकीय पुस्तकालये इदानीमपि अतीव प्राचीनं शुद्धं च एतस्य तावत् सैद्धान्तिकं स्वरूपम् अर्थात् सैद्धान्तिक यद् ग्रंथ विशेषं वर्तते तस्य संग्रहोऽपि यत्र कृतमस्ति। गोलवार्तिक समाप्तौ ग्रंथ रचनादि समयश्च वर्णितमस्ति। यथा पश्यन्तु अग्रे तेन उल्लिखितं गुणवेद सरेन्दु सम्मिते सककाले नगरे पुरे सितुः वसता वाराणसी मध्यगे नारसिंहेन विनिर्मितं तिदम् निजे तत्त्वमिते वर्षे सौरभाष्ये मया कृतं 35 वर्षे वासना वार्तिकं कृतं नवीन युक्ति प्रतिपादनेन पूर्वोक्त तंत्रादपि सद्विशेषं नर प्रणीता नृहरि प्रणीतं
स्वकीय कार्यम मार्जैः स्वधिया विचार्यम विप्रो महाराष्ट्र सुगीत कीर्तिर बभूव रामो गण कार्य वंद्यः अग्रणीस्तैस्तरीयाणां भट्टाचार्यस्तु ललोक्तयः आसीन मीमांसकश्रेष्ठ कुमारिल इवापरः गोत्रे भरद्वाज मुनिः पवित्री दिवाकरस्तत्तनयो बभूव वेदांत शास्त्राभ्यसनेन काश्यां जह पुण्यराश्यां तनुमुत्ससर्ज सांवत्सरार्जस्य दिवाकरस्य श्रीकृष्ण दैवज्ञ इति प्रसिद्धः बभूव पुत्रः सुतरां पवित्रः सतीर्थकर्त्राखिल शास्त्रवेत्ता तज्जस्तु तस्यैव कृपालवेन तातानुजावाप्त समत्सद्विद्यः सद्वासनावार्तिक नामधेयं ग्रंथम नृसिंहो रचयां बभूव। अस्मिन् श्लोके तावत् विस्तरेषु वर्षवर्णनम् अस्यानुजेन शिवदैवज्ञेन मुहूर्तचिन्तां चूडामणौ कृतम्। तदर्थं तावत् शिवदैवज्ञवर्णनम् अपि द्रष्टुं शक्यते। शताधिकसहस्रत्रय श्लोकसङ्ख्या सौरभाष्ये 5,500 श्लोकसङ्ख्या शिरोमणि वार्तिकी च अस्ति। अस्मिन् प्रसंगे तावत् सौरभाष्यादौ सप्तमे श्लोके तावत् उक्तमस्ति श्री विष्णु संज्ञक पितृविमुखारविन्दान् मल्लारि संज्ञ वदनादधिगम्य विद्यां सौरागमाब्धितरणाय नृणां करोमि भाष्य लवं बहुविचार विशेषरम्यम्। अनेन तावत् स्वपितृव्यानां बेसुमल्लारी संज्ञाभ्याम् अस्य मठनं स्फुटमेव। गोलाध्याय यंत्राधिकाय वासना वार्तिके बहूनां स्वयंवः यंत्राणां नामानि लिखितानि सन्ति। यथा तत्र पश्यन्तु मयूर यंत्र, ब्रह्मचारी यंत्र, सरवेद यंत्र, वधुवर योग्य यंत्र, मेषाद्युद्ध यंत्र, शंखवादन यंत्र, घंटा पटहलादिकवादन यंत्र, वानर यंत्र, घटी यंत्र, हंस यंत्र आदिनी स्वयंवः गोल यंत्रादिनी च बहुधा यंत्राणि भवन्ति। आचार्येण यंत्र प्रसंगे तावत् बहु सुष्ठुतया बहु च निरूपितमस्ति। इदानीमपि यदि अस्माभिः सिद्धांत शिरोमणि ग्रंथस्य अध्ययनं क्रियते चेत् आचार्य नृसिंहदेवस्य या वासना वार्तिक टीका वर्तते सा अतीव रमणीया वर्तते। यतोहि यत्र कुत्रापि तावत् आचार्येण तावत् शिरोमणि ग्रंथे तावत् भाष्ये न निबद्धम् अस्ति, वासना भाष्ये तस्य स्वरूपं न दृश्यते। तत्र किं भवति, आचार्येण तावत् नृसिंहदैवज्ञेन तस्मिन् प्रसंगे अतीव विस्तरेण चर्चितम् अस्ति। विषयस्य समुद्घाटनपूर्वकं किमपि काल्पनिकम् उदाहरणमपि तत्र निवेशितम् अस्ति, येन माध्यमेन अस्माभिः सारल्येन तद्गत विषयस्य तद्विधिश्च सारल्येन अस्माभिः परिज्ञातुं शक्यते। न केवलम् आचार्येण ग्रन्थेऽस्मिन् केवलम् उदाहरणमिव प्रस्तुतम्, अपि युक्तिरपि प्रसिद्धा। अन्येषु ग्रन्थेषु केन प्रकारेण इदं तावत् खण्डितम् अस्ति तस्य अभिप्रायश्च कः वर्तते, एतस्य संयोजनं वियोजनपूर्वकं ग्रन्थस्यास्य यत् तात्विकं समीक्षणं वर्तते तत्र टीकया आचार्येण कृतमस्ति। मित्राणि, आचार्य तावत् मकरन्दसारिणी या वर्तते इदानीमपि अतीव प्राचीना अतीव महत्तरं स्थानं च लभते तस्य। कथमिति, इदानीमपि काश्यां नहि अपितु समस्तेऽपि भारते पंचांग निर्माणाय अस्य ग्रन्थस्य महती उपयोगिता वर्तते। ये केपि सूर्य सिद्धांत मतावलंबिनः जनाः सन्ति तैः प्रायशः मकरन्द सारणीम् अधिकृत्य ग्रहाणां ज्ञानं सारल्येन कर्तुं शक्यते।
मकरंद सारणी द्वारा ग्रह निर्माणम पंचांग निर्माणम वा इदानीमपि क्रियते तथा च आचार्य तावत् अस्माभिः आचार्य मकरंदेन काश्यां येन प्रकारेण इतस्य सारणे निर्माणं कृतं स तु अद्वितीयं स्थानं मन्ये तावत् काश्यां। काशीस्थाः केचन इव विद्वांसः सन्ति येन तावत् ज्योतिषशास्त्रम् अधीत्य एतत् ज्योतिषशास्त्रोपरि कार्यम् अपि कृतवान् इति। वस्तुतः आचार्य मकरंद दैवज्ञेन सूर्य सिद्धान्तानुसारं तावत् ग्रन्थं प्रणीतवान्। एतस्य यदि सारांशिका अस्माभिः विचार्यते सारश्च निरूप्यते चेत् किं भवति, तावत् काशी निवासी आचार्य मकरंद दैवज्ञः पंचांग निर्माणस्य क्षेत्रे अद्वितीयं स्थानं प्राप्तवान्। अस्मिन् ग्रन्थे पंचांग साधनं प्रतिपादितमस्ति। अस्य ग्रन्थस्य साहाय्येन दैवज्ञः तावत् काश्यां मिथिलायां च पंचांग निर्माणं कुर्वन्ति। इदानीमपि अस्य ग्रन्थस्य महती उपयोगिता लोकप्रियतायाः कारणेन ज्ञायते यदस्मिन् ग्रन्थे विविधाः टीकाः जाताः। ज्योतिष क्षेत्रे अपरं नाम नरसिंह दैवज्ञस्य इति वर्तते। मध्यम ग्रह सीधी अस्य रचना वर्तते। नरसिंहः कौशिक गोत्रीयः केशव द्वितीयस्य च कुले जन्म अलभत। तस्य पिता प्रसिद्धस्य गणेश दैवज्ञस्य भ्राता आसीत्। एवं उभौ दैवज्ञौ ज्योतिषवाङ्गमयं समृद्धं कृतवन्तौ। अनेन प्रकारेण अत्रैव यदि अस्माभिः विचार्यते चेत् अत्रैव अस्य पाठस्य संसिद्धिः जायते। अतः अत्रैव मया विरम्यते। जयतु भारतम, जयतु संस्कृतम।